नमस्कारः। अहं प्रशान्त ढाली अस्मि। अहं पश्चिमबङ्गप्रदेशस्य कलिकाताप्रदेशे कलिकातानगरे तिष्ठामि। अहम् एकः शोधच्छात्रः। अहम् अधुना PhD कार्यं करोमि। PhD अर्थात् शोधच्छात्रः। मम विषयः उपनिषद् च योगदर्शनं। तत्र अहं गवेषणाकार्यं करोमि। इतोपि विश्वविद्यालयमध्ये इतोपि छात्राणां कृते अपि पाठयामि। धन्यवादः। अहम् एकः संस्कृतशोधच्छात्रः। मम शोधकार्यम् अहं कृतवान्। अहं PhD इति कार्यं कृतवान्। तद् भाषा संस्कृतमस्ति। परन्तु अहम् अधुना इच्छामि, अहम् अधुना कृतवान्। बहवः जनाः मम पार्श्वे आगच्छन्ति। ते वदन्ति अहं संस्कृतं वक्तुम् इच्छामि, अहं संस्कृतं वदामि च। अहं तेषां पाठयितुम् इच्छामि। भवन्तः यदि आगन्तुम् इच्छन्ति आगच्छन्तु, कापि समस्या नास्ति। हिंदी में बोलना है थोड़ा, सुनिए। हमारे जो जीवन है उसमें हम लोग बहुत सारे भाषाएं, बहुत सारे लोगों के साथ परिचय होते हैं। हम लोग बोलते हैं ये भाषा हम नहीं बोल सकते, ये काम हम नहीं कर सकते। ऐसा कभी नहीं हो सकते। हम नहीं कर सकते, ऐसा कुछ काम ही नहीं है जिंदगी में, ऐसा कुछ काम ही नहीं है इस पृथ्वी में। हम लोग सब कुछ कर सकते हैं। तो आप लोग सोच रहे हैं ना, संस्कृत आप लोग बोल नहीं सकते। संस्कृत बोलने का, संस्कृत सीखने का और कुछ सीखने का कई उम्र नहीं होते। तो उम्र के हिसाब से आप लोग सोच रहे हैं हम लोग तो बोल नहीं सकते। आप लोग मत सोचिए, आप लोग आइए मेरे पास, आप लोग बोलिए। मेरे जैसा बहुत सारे लोग हैं, वो लोग भी संस्कृतम सिखाते हैं, संस्कृतम बोलते हैं। तो आप लोग बेटा चिंता मत करिए, उम्र का कोई काम नहीं, सीखने का कोई उम्र नहीं। सही है, धन्यवाद। विषयः संस्कृतं। संस्कृते बहवः जनाः वदन्ति, संस्कृतविषये अपि वदन्ति, ये तावत् भारतीयाः सन्ति। वयं च तथा च अत्र ये जनाः सन्ति ते केवलं वदन्ति संस्कृत एव मृता भाषा। संस्कृतं मृता भाषा नास्ति, संस्कृतं मृतभाषा नास्ति। संस्कृतेन सर्वे एव वक्तुं शक्नुवन्ति। संस्कृतेन केवलं वृद्धाः न वदन्ति। अधुना युवकाः युवती सर्वे एव वक्तुं शक्नुवन्ति। परन्तु वयं किं जानन्ति जानीमः, वयं जानीमः किम् अत्र ये केवलं संस्कृतेन वदन्ति, ते केवलं वृद्धाः जनाः। परन्तु अस्मिन् समये वयं प्रचारं कुर्मः, ये तावत् युवकाः सन्ति, ते केवलं संस्कृतेन न वदन्ति, ते केवलं बङ्गभाषां न वदन्ति, केवलं हिन्दीभाषां न वदन्ति, केवलं आङ्ग्लभाषां न वदन्ति। सर्वे एव प्रचेष्टां कुर्वन्तु संस्कृतभाषायां वक्तुं। तर्हि अस्माकं देशस्य गौरवं भविष्यति। अस्माकं युवानां कृते वयं प्रचेष्टां कुर्मः, ये तावत् ते अपि संस्कृतेन वक्तुम् आगच्छन्तु। संस्कृतं बहु सुमधुरं भाषा। भारतवर्षस्य अतीव प्राचीनतमा भाषा एषा भाषा। एषा भाषायाः माधुर्यं भारतवर्षे च पृथिव्यां बहूनि देशेषु अपि वर्तन्ते। तर्हि अस्माकं केवलं करणीयं, सर्वेषां प्रचारणीयं संस्कृतभाषायाः प्रचारम् अवश्यमेव करणीयम्। एवं च अस्माकम् अधुना यत् प्रदेशे वयं तिष्ठामः तत्र गत्वा, इतोपि आश्रमे अपि गत्वा, इतोपि मन्दिरे गत्वा, इतोपि विश्वविद्यालये गत्वा, सर्वत्र अपि प्रचारं करिष्यामः। प्रचारं विना कदापि वयं संस्कृतं वक्तुं न शक्नुमः। संस्कृतमध्ये किं किम् अस्ति, रामायणं च महाभारतं च इति अस्माकं सनातनशास्त्रं केवलं न। संस्कृतमध्ये बहूनि शास्त्राणि तथा च अस्माकं जीवनस्य बहूनि अध्यायानि अपि सन्ति, अध्यायाः सन्ति। अत्र वयं प्रचेष्टां कुर्मः, संस्कृतेन वक्तुम् इच्छामः। एतत् एव। कापि जनाः प्रश्नं पृच्छन्ति, संसदे अपि पृच्छन्ति, संस्कृते किमपि न वदन्ति, तर्हि संस्कृतस्य प्रचारता किमर्थं प्रयोजनं? संस्कृतवाक्यस्य, संस्कृतभाषया किं प्रयोजनमस्ति? तर्हि अहं वदामि, भारतस्य कति ग्रामाणि संस्कृतभाषया वदन्ति। चलिए चलतु शृण्वन्तु।
भारते किञ्चन ग्रामः अस्ति, किञ्चन ग्रामाः सन्ति येषु संस्कृतभाषा प्रात्यहम् उपयुज्यते। तर्हि तन्मध्ये मत्तूर्, कर्णाटकराज्ये मत्तूर् अस्ति, यः संस्कृतग्रामः, एषः ग्रामः अतीव प्रसिद्धः संस्कृतभाषया। भवन्तः न जानन्ति तर्हि शृण्वन्तु। अत्र निवासिनः प्रतिदिनं संस्कृतभाषया संवादं कुर्वन्ति। अत्र निवासिनः प्रतिदिनं संस्कृतभाषया संवादं कुर्वन्ति। इतोपि बालकाः अपि बालककालादेव संस्कृतं पठन्ति। ते केवलं वृद्ध्यं भूत्वा न कुर्वन्ति, ते बालक इव कुर्वन्ति। इतोपि हसवल्ली नाम एकः ग्रामः अस्ति, तत्र कर्णाटकमध्ये। तत्र मत्तूरु ग्रामस्य निकटे एव स्थितः अन्यः संस्कृतग्रामः हसवल्ली। अत्रापि संस्कृतं व्यावहारिकभाषा अस्ति। यत्र वयं व्यवहारभाषायां हिन्दी, आङ्ग्लो या इतोपि अस्माकं प्रदेशस्य भाषायां वार्तालापं कुर्वन् अस्मि, परन्तु अत्र संस्कृते न कुर्वन्ति। इतोपि झीरी मध्यप्रदेशस्य झीरी अस्ति, मध्यप्रदेशस्य झीरी। तत्र एषः ग्रामः राजगढजनपदे स्थितः, राजगढजनपदतः तत्र। अत्रापि संस्कृतसमालोचना वा समालापभाषारूपेण प्रयुज्यते। इतोपि महापुरुषपट्टनम्, ओडिशाराज्यस्य महापुरुषपट्टनं नामकम् इति ग्रामः अस्ति। तत्रापि केन्द्रपराजालीयां स्थितम्। अत्र जनाः संस्कृतभाषायां संवादं कुर्वन्ति, ते वार्तालापं कुर्वन्ति संस्कृतभाषया आधारीकृत्वा। तर्हि अत्र कापि समस्या नास्ति। इतोपि बहवः ग्रामाः, इतोपि वाघुबलायां हरियाणाराज्यमध्ये अस्ति। अत्रापि संस्कृतभाषया प्रचाराय विशेषं यत्नं क्रियते। तत्र बहवः जनाः संस्कृतं न वदन्ति। तर्हि वयं किमर्थं पृच्छामः ये के संस्कृतं वदन्ति? वयं संस्कृतं न वदामः। भारतस्य संस्कृतभाषिणां ग्रामाणां संख्या अधुना 10,000 भविष्यति। अस्तु, इतोपि ग्रामाः एव दृश्यन्ते, ग्रामाः एव षट् या सप्त ग्रामाः अपि सन्ति, ते केवलं संस्कृतं न वदन्ति। तर्हि संस्कृतभाषा भारतीयसंविधानस्य अङ्गीक्रियते इति अस्माकम् अवश्यमेव कर्तव्यं। प्रत्येकशब्दे केचन नवीनग्रामाः अपि संस्कृतभाषायाः अध्ययनं प्रयोगं च कुर्वन्ति। तर्हि वयं किमर्थं न प्रचेष्टां कुर्मः? संस्कृतभाषया अभ्यासं कुर्मः, संस्कृतभाषायां प्रचारं कुर्मः, संस्कृतभाषायां वयं वदामः। एतत् अस्माकं कर्तव्यम्। अस्माकं भारतमध्ये बहवः राज्याः सन्ति, राज्यः वा प्रदेशः। तत्र बहवः जनाः विभिन्नानां भाषाणामपि वदन्ति। बङ्गजनाः बङ्गभाषायां, तमिलजनाः तमिलभाषायां, महाराष्ट्रजनाः मराठाभाषायां, पञ्जाबीजनाः पञ्जाबभाषायाम्। इतोपि बहवः जनाः ते केवलं तेषां भाषणं प्रमोशनं कुर्वन्ति। प्रमोशन् इत्युक्ते तत्र गर्वं कुर्वन्ति ते तद्भाषायां वक्त्वा। परन्तु वयं जानीमः, सर्वे जानीमः किं संस्कृतभाषा। अत्र पूजापाठः भवति, सर्वत्रैव हिन्दुजनाः पूजां कुर्वन्ति। तत्र पूजां मध्ये ते केवलं संस्कृतभाषायां वदन्ति, संस्कृतभाषायां पूजापाठं कुर्वन्ति, संस्कृतभाषायां पूजापाठं चालयन्ति, उपदेशं ददाति, श्लोकाः पठन्ति। तर्हि अस्माकं देशस्य सर्वे मिलित्वा यदि संस्कृतभाषाम् आह्वयति, आगच्छतु संस्कृतभाषां वदामः, सर्वे मिलित्वा संस्कृतभाषां वदामः, तर्हि कापि समस्या नास्ति। तर्हि वयं मिलित्वा सर्वे वदामः, वयं संस्कृतेन वदामः। अस्माकं प्रियभाषा संस्कृतभाषा, अस्माकं रूट् भाषा, रूट् इत्युक्ते शिखर अर्थात् मूलः संस्कृतभाषा। तर्हि वयं न जानीमः संस्कृतम्, एतत् न वदन्ति। सर्वे एव संस्कृतं वक्तुम् इच्छामः, सर्वे एव संस्कृतं जानन्ति, तर्हि कापि समस्या नास्ति। तर्हि संस्कृतस्य प्रचारम् अवश्यमेव कर्तव्यं। संसदे अपि अस्माकम् आवाज़् इत्युक्ते शब्दं करणीयं, सर्वेषां शब्दं करणीयं। वयं संस्कृतेन वदामः, संस्कृतं वदामः, एतद् अवश्यमेव कर्तव्यं। तर्हि अस्माकं देशस्य भाषा, राष्ट्रभाषा संस्कृतभाषा आदरणीयं भविष्यति। हिन्दीभाषायां
अनेके जनाः न आह्वयति। हिन्दीभाषायां वयं न वदामः, तामिलजनाः वदति वयं तामिल् वदामः, बङ्गजनाः वदति अहं बङ्गभाषां वदामः, इतोपि मराठीजनाः, इतोपि राजस्थानीजनाः, ते केवलं वदन्ति अस्माकम् आञ्चलिकभाषा अस्ति, परन्तु सर्वेषां बन्धनं कृत्वा संस्कृतभाषायामेव रक्षां कुर्वन्ति। तर्हि संस्कृतभाषायाम् अवश्यमेव अस्माकं पठनीयं वदनीयं च। तर्हि संस्कृतम् अस्माकं देशस्य च राष्ट्रस्य भाषा भविष्यति, एतत् मम आशयः। धन्यवादः।